नमस्कारः। मम नाम श्रीविद्या। ऐऐटि रूर्की संस्कृतभारती मध्ये मौखिकपरीक्षार्थं तृतीयः विषयः अत्र प्रेषितुम् इच्छामि। तृतीयः विषयः अस्ति संस्कृतपठन अनुभवकथनम्। अहं किञ्चित् काले संस्कृतव्याकरणे विषये ज्ञातुं प्रयत्नं कृतवती। गतवर्षे ऐऐटि रूर्की संस्कृतभारती नवरात्रिसमये विजयदशमी-दिने सुभाषितसंस्कृतम् इति कार्यक्रमे आरम्भं कृतवन्तः। सुभाषितसंस्कृतकार्यक्रमे पञ्चविभागाः सन्ति। शिक्षकाः बहूनि व्याकरणविषयानि सुलभेन पाठितवन्तः। अहं किञ्चित् पठित्वा बहूनि विषयानि ज्ञातवती, सन्तोषम् अनुभवति। सुभाषितसंस्कृतकार्यक्रम मम संस्कृतपठनाय प्रथमः मार्गदर्शकः। अहम् अधिकं संस्कृतविषयं ज्ञातुम् इच्छामि। ज्ञानार्थं संस्कृतं पठामि, सन्तोषम् अनुभवामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः।